Saptas. Reach Ayurveda to age. My love for Charaka. The first ever national level video contest on behalf of Charaka Jayanti 2020. Presented by Team Aptas. Patanjala Mahabhashyash Charakah Prati Samsutaihi Manovah Kaya Doshanam Hartre Rahipataye Namaha Shri Gurubhyo Namaha Sarvebhya Namaskaraha Mama Nama Ashwath Narayanaha Aham Mangaluru Nagare Karnataka Ayurveda Mahavidyalaye Pathami Adhunika Kale Charaka Samhitasya Vaishishtyam Mahatvam Cha Etasmin Vishaye Yathamati Nirupayami Charaka Samhitayam Ye Vishayaha Vartante ते सर्वेपि प्रमाणैः सह विनिरूपिताः चरकसंहिता आधारेण जीवनपद्धति अस्माकं भवति चेत् जीवेम शरदशतम् इति वेदवाक्यम् अनुसृतं भवति चरकसंहितायां शारीरिकस्वास्थ्यं मानसिकस्वास्थ्यं वैयक्तिकस्वास्थ्यं सामाजिकस्वास्थ्यम् इति कथं संरक्षणीयं कथं च वर्धनीयम् इति बहवो विषयाः सविस्तरं निरूपितः चरकसंहितस्य रचनाकालः न केनापि ज्ञातः एतेन ज्ञायते अयं प्राचीनतमात् ग्रन्थादपि प्राचीना इति ग्रन्थः प्राचीना वर्तते परन्तु ग्रन्थे प्रतिपादितेषु विषयेषु अर्वाचीनता एव भवति यतोहि अद्य अपि बहूनां रोगाणां चिकित्सा चरकसंहिता आधारेण एव भवति रोगसङ्क्रमणविषये बहवो विषयाः चरकसंहितायां विलासन्ते नासिका नखा मुखादि इमानि इन्द्रियाणि पुनः पुनः न स्पर्शनं भोजनकाले हस्तपादयोः शुद्धता अपेक्षिता मुखप्रक्षालनम् एव भोजनं कर्तव्यम् असंवृतमुख जुम्बा क्षवतु हास्य आदि न प्रवर्तयेत् इत्यादि एतेन ज्ञायते आधुनिक साधनानि विनापि चरकाचार्याः अत्युत्तमं साधनम् अकरोत् एवं चरकाचार्येण यदुक्तं तत् आधुनिककालेपि संगीतं श्वः चरकजयन्तिः वर्तते चरकसंहिता अध्येतॄणाम् अध्यापकानां सर्वेषां चरकजयन्तिः शुभाशयाः धन्यवादाः Subscribe and share this video to all and join hands with us to reach Ayurveda to each.